श्रीपाद श्रीवल्लभस्त्वं सदैव श्रीदत्तास्मान्न पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टाद्दुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तो दीपस्त्वं त्राता योगक्षेमकृसद्गुरुस्त्वम् त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टाद्दुद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारन्नो वीक्ष ईशास्तजूर्ते घोरात्कष्टाद्दुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न ना भरता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानंदमूर्ते घोरात् कष्टाद् उद्धरास्मानमस्ति श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्रीवासुदेवानन्दसरस्वतीविरचितं घोरात् कष्टोद्धारणस्तोत्रसम्पूर्णम् अवदूतचिन्तनश्रीगुरुदेवदत्त